अग्निहोत्रात्मने अंशुष्टाभ्यां नमः दर्शनोषमानात्मने तर्जनेभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुपन्थात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वक्रत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमास्यात्मने शिरसे स्वाहा चातुर्मास्यात्मने चिकाये वषटे निरूढपशुबन्धात्मने कवचाय हुं ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषटे सर्वक्रत्वात्मने अस्त्राय वटे भूर्भुवस्सुवरोमिति भुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाकृतमेकमीजमनुजं रुद्रानुवाकाञ्जपन् ध्याये दीक्षितसिद्धये ध्रुवपदं विप्राविषिञ्चे शिवम् ब्रह्माण्डव्याप्तदेहावसमाना भुजङ्गाः कण्ठे कालाकपर्दा कलिगलिगला चण्डकोदण्डहस्ताः त्रिष्ठा रुद्राक्षमाला प्रकटविभवायुषाम्भवा मूर्तिभेदाः रुद्राश्री रुद्रसूक्त प्रकटविभवान प्रयच्छन्तु सौख्यम् शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकम् शुद्धं पूर्णं चिदानन्दं सदा शिवं भजे। गणपतिगुं अवामहे कविकवीनाम् उपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सेदसादनम् श्रीमहागणपतये नमः। शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोच्च मे प्रसोच्च मे सीरञ्च मे लयश्च मरुदञ्च मे अमृतञ्च मे अयस्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे अभयञ्च मे सुरञ्च मे शयनञ्च मे सोषा च मे सुदिनञ्च मे। ओम शांति शांति शांति। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यवभूतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैष शिवतमा शिवं भगवते तनोः शिवा शरव्यायातवतया नो रुद्रमृडय या ते रुद्र शिवा तनोरघोरा पापकाशिनी तया नस्तनुवायन्तमया गिरिशन्ता विचारये यामिषुं गिरिशन्तहस्ते विमर्श्यस्तवे शिवाङ्गिरित्रतां गुरुमाहिगुंसे पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्चावदामसे यथा न सर्वमिज्जगदयक्ष्मगुं सुमना असत् अभ्यवोचदति भक्ता प्रथमो दैव्याभिषक् अहीगश्च सर्वान् जम्बयत् सर्वाश्च यातु धान्यः असौर्यस्ताम्रो अरुण उत भद्रस्वमङ्गलः
ये चेमागं रुद्रा अभितो दिक्षुश्रुता सहस्रशो वैशाखं वेदयीमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नुदहार्यः उदैनं विश्वाभूतानि सदृष्टा मृणयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अतो ये अस्य सत्त्वानो हन्तेभ्योऽतरन्नमः प्रमुञ्चतन्वनस्वमुभयोरात्रियोर्जायाश्च ते हस्तयिषवः पराता भगवो वप अवतत्यतनुस्वगुं सहस्राक्षजते शुते निशीर्षल्यानां मुखा शिवो नः सुमना भवान् विद्यन्तनुत्कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येष आगुणस्य निषङ्गतिः याते हेतुर्मेढष्टमहस्ते बभूवते तनुः त्रयास्मान् विश्वतस्वमयक्ष्मया परिद्भुज नमस्ते अस्वायुधाय नाथताय कृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् गृणक्तु विश्वतः अतो ययिषुधिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन्विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्रिषेमदेवतीनां पतये नमो नमो बभ्रजाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बलस्येत्यैरतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सोताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो उच्चैर्घोषाय तर्दयते वत्थीनां पतये नमो नमः कृष्णवीताय दामते सत्त्वनां पतये नमः नमः समानाय निर्व्याधिनां व्याधिनीनां पतये नमो नमः ककुवाय निषङ्गिने स्थेनानां पतये नमो नमो निषङ्गिन यशोधिमते तस्कराणां पतये नमो नमो पञ्चते परिपञ्चते स्नायूनां पतये नमो नमो निचरवे परिचरायारण्यानां पतये नमो नमः श्रीकाव्यभ्यो जिगागं सद्योमुष्णतां पतये नमो नमो शिवभ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषणे गिरिचराय गौञ्चानां पतये नमो नमः ईशुमद्योदन्वावेभ्यश्च भो नमो नमः आदन्वानेभ्यः सरिददानेभ्यश्च भो नमो नमः आयच्च
विद्याभ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो तावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः व्याधिनीभ्यो विविद्यन्तेभ्यश्च वो नमो नमः गणाभ्यस्त्रगुंहतेभ्यश्च वो नमो नमः कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमः प्रातेभ्यो प्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महाभ्यः शुलकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः साक्षाभ्यो रथकालेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईश्वरभ्यो तन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्वनेभ्यश्च वो नमो नमः श्वाभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्धिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च पिविष्टाय च नमो मीनोष्टमाय चेषुमते च नमो रसाय च वामनाय च नमो बृहदे च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च शीघ्राय च नमः ओर्याय च वस्वन्याय च नमः श्रोत्रस्याय च द्वीभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पदल्वाय च नमो जगन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्द्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चापविन्दते च नमो वर्मिणे च वरोचिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दन्तव्याय च हनन्याय च नमो कृष्णवे च प्रभृशाय च नमो दूराय च प्रहिताय च नमो निषङ्गिने जयसुतिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः कार्याय च नीत्याय च नमः सोऽध्याय च सरस्याय च नमो नान्याय च वैशन्ताय च नमः कोऽप्याय
वद्याय च वद्याय च नमो वश्याय च वश्याय च नमो मेघ्याय च विद्युत्याय च नमः इंद्रियाय च तप्याय च नमो वाद्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे जानीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमः दैत्याय च कोल्याय च नमः भाग्याय च भाग्याय च नमः प्रकरणाय चोत्तरणाय च नमः आचार्याय च लाज्याय च नमः यष्ट्याय च पैन्याय च नमः दिगत्याय च प्रभाज्याय च नमः हिरण्याय च प्रपत्याय च नमः किगुंशिलाय च शयनाय च नमः कपर्दिने च पुरस्तये च नमो गोष्ट्याय च गृह्याय च नमः स्तव्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः वागुंसव्याय च रजस्याय च नमः शुष्याय च हरिद्याय च नमो लोप्याय च लप्याय च नमः ओर्म्याय च सौम्याय च नमः पर्ण्याय च पर्णजद्याय च नमो पगुरमाणाय च विघ्नते च नमः आख्यते च प्रक्षिदते च नमो वक्किर्केभ्यो देवानागुं हृदयेभ्यो नमो वृक्षेणकेभ्यो नमो विचिन्वत्येभ्यो नमः आनिर्हतेभ्यो नमः आमीमर्केभ्यः द्राप्ये अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां माभेर्मा रोमो येषां किञ्चनाममते याते रुद्रशिवा तनो शिवा विश्वाह वेशति शिवा रुद्रस्य वेशति तया नो मृणजीवसे इमागं रुद्राय तवसे कपर्दिने जयकेराय प्रभरामहे मध्यं यदा न शमसत्रिपदे चतुष्पदे विश्वं पुष्कन्द्रामे अस्मिन्ननातुरम् मृडानो रुद्रोधनो मयस्कृते क्षयद्वीराय नमसा विधेमते यश्चञ्चयोश्च मनुराय च पिता तदस्याम तव रुद्रः प्रणीतो मानो महान्तमुदमानो अर्भकं मानो क्षन्तमुदमानभुक्षितम् मानो वदेः पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो योषुमानो अश्वेषुरीरिषः वेदान्मानो रुद्रभामितो वदेर् हविष्मन्तो नमसा विधेमते आराते गोज्ञमुदपूरुषग्ने क्षयद्वीराय सुम्नमस्ने ते अस्तु रक्षाचनो अधिचदेव ब्रूह्यदाचनः शर्म यश्च द्विवर्हाः सुहिश्रुतं गर्तसदयुवानं मृगन्न भीममुपहात्ममुग्रम् मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः
परिणो रुद्रस्य हेतुर्वृणक्तो परिद्वेषस्य दुर्मतिरगायो अवस्थिता भगवद्यस्तनुष्वमेढ्वस्तोकायतनयाय मृडय मेढष्टमशिवदमशिवो नः सुमनाभव अधर्मे वृक्ष आयुधन्निदाय कृत्रिम्बसान आचर पिनाकं बिभ्रदागहि विजृतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याः एषागुं सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यन्नमेऽन्तरिक्षे भवा अधि नीलग्रीवा शितिकण्ठा शर्वा अधः क्षमाचराः नीलग्रीवा शितिकण्ठा दिवगुं रुद्रा उपस्मृताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्तपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पदां परिरक्षय ऐलवृदायं ये तीर्थानि प्रचरन्ति सुखावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रादितस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशोर्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं ग्रीष्मो यश्च नोऽन्वेष्टितं भोजं वेददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् पूर्वारुषमिव वन्दनात् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टुह्यस्विषु सुदन्वायो विश्वस्य क्षयति वेषजस्य यश्वा महेशो मनसाय रुद्रं नमो देवमसुरं दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेशजो यगुं शिवाभिमर्शनः ये ते सहस्रमयुतं पाशा मृत्यो मत्र्याय हन्तवे तानि यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो अग्ना विष्णु सजलाय मावर्धन्तवाङ्गिरः युम्नेर्वाजे विरागतम् बालश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे भेदश्च मे क्रतुश्च मे स्वरश्च मे शोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे अपानश्च मे ध्यानश्च मे सुश्च मे चित्तं च महाधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रश्च
रौद्रं च मे दक्षश्च मे बलं च मवोजश्च मे सहश्च म आयुश्च मे जरा च आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे अंगानि च मे स्थानि च मे परागंसि च मे शरीराणि च मे ज्येष्ठ्यं च महाधिपत्यं च मे मन्युश्च मे वामश्च मे मश्च मे वश्च मे क्षेमा च मे महिमा च मे महिमा च मे प्रतिमा च मे भस्मा च मे द्रागुया च मे वृद्धं च मे वृद्धश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च त्वयश्च मे क्रीडा च मे मादश्च मे जातं च मे जनिष्यमानं च मे सोक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुमदं च मरुद्धं च मरुद्यश्च मे कृप्तं च मे कृत्यश्च मे मदश्च मे सुमदश्च मे शं च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे कविनं च मे यन्ता च मे दत्ता च मे क्षेमश्च मे गतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे रसोश्च मे शिवं च मे रयश्च मरुतं च मे अमृतं च मे अयस्मं च मे रामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे मित्रं च मे अभयं च मे सुखं च मे शयनं च मे सोषा च मे सुदिनं च मे ऊर्च मे सोनृता च मे भयश्च मे रसश्च मे कृतं च मे मधु च मे सत्यश्च मे सपेतश्च मे कृष्णश्च मे वृष्टिश्च मे जैत्रं च औद्भिद्यं च मे रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णधरं च मे क्षितिश्च मे भूयवाश्च मे नं च मे शुच्च मे प्रेयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुर्गाश्च मे खर्माश्च मे गोधूमाश्च मे मधुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शेषं च मे तपुश्च मे श्यामं च मे लोहं च मे अग्निश्च म आपश्च मे वेरुदश्च म ओषधयश्च मे कृष्णपच्यं च मे अकृष्णपच्यं च मे राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तं च मे विद्यश्च मे भूतं च मे भूतिश्च मे वसु च मे वसयश्च मे कर्म च मे शक्तिश्च मे त्रश्च मयेमश्च मयितिश्च मे गतिश्च मे अग्निश्च महीन्द्रश्च मे सोमश्च महीन्द्रश्च मे सविता च महीन्द्रश्च मे सरस्वती च महीन्द्रश्च मे पूषा च महीन्द्रश्च मे बृहस्पतिश्च महीन्द्रश्च मे
मित्रश्च मयेन्द्रश्च मे वरुणश्च मयेन्द्रश्च मे त्वष्टा च मयेन्द्रश्च मे धाता च मयेन्द्रश्च मे विष्णुश्च मयेन्द्रश्च मे शिरो च मयेन्द्रश्च मे मरुतश्च मयेन्द्रश्च मे विश्वे च मे देवान्द्रश्च मे पृथिवी च मयेन्द्रश्च मे अन्तरिक्षं च मयेन्द्रश्च मे द्यौश्च मयेन्द्रश्च मे दिशश्च मयेन्द्रश्च मे मूर्धा च मयेन्द्रश्च मे प्रजापतिश्च मयेन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे धाम्यश्च मेऽधिपतिश्च मौमागुंसुश्च मेऽन्तर्यामश्च महेन्द्रवायवश्च मे मैत्रा वरुणश्च महाश्विनश्च मे प्रस्थानश्च मे शुक्रश्च मे मन्त्रे च महाग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुतग्रहाश्च मे दिग्राह्याश्च महेन्द्राज्ञश्च मे वैश्वदेवश्च मे मरुत्तदीयाश्च मे महेन्द्रश्च मादित्यश्च मे सामित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्रीपदश्च मे आर्योजनश्च मे यज्ञश्च मे बर्हिश्च मे वेदिश्च मे दिष्णियाश्च मे सुषश्च मे चमसाश्च मे ग्रावानश्च मे स्वरवश्च मौपरवाश्च मे दिशवने च मे द्रोणकलशश्च मे वायव्यानि च मे घोरवृच्च महालवलीयश्च महाग्नेन्द्रं च मे हरिन्दानं च मे गृहाश्च मे सदश्च मे पुरोडाश्च मे पचदाश्च मे वमृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे कर्श्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे अदितिश्च मे तेजश्च मे जौश्च मे चक्वरे रङ्गुलयोदिशश्च मे यज्ञेन कल्पन्तामृक्ष मे साम च मे सोमश्च मे यजश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रतन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे द्रविश्च मे त्रवे च मे नित्यवाच्च मे नित्यौहि च मे पञ्चाविश्च मे पञ्चावि च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौहि च मे वैष्णवाच्च मे वैष्णौहि च मौक्षा च मे वचा च मऋषभश्च मे वेगश्च मे अनड्वाञ्च मे धेनश्च आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एकाच मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे
एकत्रिकं षट्चमे त्रयस्त्रिकं षट्चमे चतस्रश्च मे ष्टौचमे द्वादशचमे षोडशचमे विगंशतिश्चमे चतुर्विगंशतिश्चमे षाविगंशतिश्चमे द्वात्रिगंशच्चमे चत्रिगंशच्चमे चत्वारिगंशच्चमे चतुश्चत्वारिगंशच्चमे पाचस्तारिगंशच्चमे पाचश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मोघाश्च वृष्णियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च बृहस्पतिरक्ता मदानि सगव्यषद्विश्वे देवासोक्तवाच पृथिवीमा सर्वा मायिकंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमते देवेभ्यो वाचमुन्यास शुश्रूषेण्याः मनुष्येभ्यस्तं देवा अवन्तु शोभाये पितरोऽनुमदन्तु ॐ शान्ति शान्ति शान्ति